हरिः ॐ श्रीश्च ते लक्ष्मीश्च वदन्या बहुरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्याक्तम् इष्णन्निघानामुं इघान सर्वलोकम् इघान विद्युद्दामः समप्रभां मृगपते स्कन्दस्थितां भीषणाय कन्याभिः करवालखेटविलसाय दस्ताभिरासेविताय हस्तैश्चक्रगदाशिखेटविशिखां चापं गुणं दर्जनी विभराणाम् अनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले ध्यानं समर्पयामि अथ चरणकमले चन्दनं त्वाङ्गन्धर्वा अगणोस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्यक्षमादमुच्यत। चन्दनं समर्पयामि चन्दनस्योपरि अक्षतान् समर्पयामि अहिरिव भोगैः वर्जेति बाहुञ्जाय हेतिं वरिबाधमानः हस्तगणो विषवायुना निर्पितवान् होमान् होमाग्निसाम्बरिपातुभिषवताः सकल सौभाग्य मांगलिक द्रव्याणि समर्पयामि अवीरं गुलालं समर्पयामि ओखधीः प्रतिमोदतवां प्रपवतीः परशुभरीः अशवा इव साजितवारीर्भिरुधाः पार इष्णवाः ऋतुकालोद्भवचरणकमले पुष्पं समर्पयामि सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले नैवेद्यार्थे उपहार नैवेद्यं निवेदयामि।